माणिक्यमौलिस्फुरत् तरन्नायकशेखराम् स्मितमुखीमपि नवक्षोरुहाम् पाणिं व्योमलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीम् सौम्यां रत्नगतस्तरक्तचरणां ध्यायेत् परम् अम्बिकाम् ध्यायेत् पद्मस्तनस्तां विकसितवदनां पद्मपत्रयताक्षीं हेमापम्बितवस्त्रां करकलितलसत् हेमपद्मं वरङ्गीं सर्वालङ्कारयुक्तां सततमपयतां भक्तानां भवानीं श्रीवेद्यं शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दासितेक्षणां सशरचापपाशां कुशाम् अशेषजनमोहिनीमरुणमल्यभूषोज्ज्वलां जपाकुसुमभासुरां जपविदा स्मरेतम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिमिरावृतं आयुक्येरामित्येव विभावयेत् महेशी ॐ पराशक्त्यै नमः। ॐ श्रीललिताम्बिकायै नमः। ॐ श्रीमात्रे नमः। ॐ श्रीमहाराज्ञै नमः। ॐ भवान्यै नमः। ॐ भवनागम्यायै नमः। ॐ भद्रप्रियायै नमः। ॐ भद्रमूर्त्यै नमः। ॐ भक्तिप्रियायै नमः। ॐ भक्तिगम्यायै नमः। ॐ भक्तिवस्यायै नमः। ॐ भयापहायै नमः। ॐ शम्भाव्यायै नमः।